ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु। ओम श्री वाग्देव्यै नमः। ओम श्री वेदपुरुषाय नमः। ओम श्री गुरुभ्यो नमः। ध्यानम् आपाताళनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिसंरुद्रानुवाकान् जपन् ध्याये दीप्सितसिद्धये द्रौपदं विप्रोभिषिञ्चेत् शिवं ब्रह्माण्डव्याप्तदेहभसितहिमरुचाभासमाना भुजङ्गैः कण्ठे कालः कपर्दा कलितशशिकलाचण्डकोदण्डहस्ता त्र्यक्षा रुद्राक्षमाला सुललितवपुषा शाम्भवा मूर्तिभेदा रुद्रश्री रुद्रसूक्त प्रकटित विभुवान् प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवभूतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुव्यामुदते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः शिवास्य रव्याय तव तया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा सन्तमया गिरिसन्ताभिषिञ्चाकसीः यामिषुं गिरिसन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहिगिं श्रीपुरुषं जगत् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यदा नः सर्वमिज्जगद एक्ष्मकं सुमना असतु अद्य वोचदधिवक्ता प्रथमो दैवोऽभिषकु अहीगिच्छ सर्वान् जम्बयन् सर्वान् च यातु धान्यः असौ यस्ताम्रो अर्णवत बभ्रुसु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु स्थिताः सहस्रसो वैशाखुं हेडयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्तमुभयोरात्योर्जां याच्यते हस्तैश्वपराता भगवो वप अवतत्य धनस्वगुं सहस्राक्षसतेषु दे निसीर्य शल्याना मुखा शिवो न सुमना भव विद्युं धनुकपद्दिनो विसल्यो बाणवागुम् उत अनेशन्न शेषो आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मय परिभुज नमस्ते अश्वायुधाय न तथाय दृष्टवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्वानुनक्तु विश्वतः अधो ईषु दिष्टवारि अस्मिन् निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरांतकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशांच पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्य पशूनां पतये नमो नमः स्वस्विञ्जराय तुषीमते पतीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवसिहेते जगतां पतये नमो नमो रुद्राय तथा विनयक्षेत्राणां पतये नमो नमो सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय सपते वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय तावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गनिषुधमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चिते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्यो नक्तं चर्यद्यभ्यां
प्रकृन्तानां पतये नमो नमः उष्णीष्णे कुरुचराय कुलिञ्चानां पतये नमो नमः विषुमद्भ्यो धन्वा विभज्य वो नमो नमः आतन्वानेभ्य प्रतिदधानेभ्य च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्य वो नमो नमः नमो नमो सद्यभ्यं विद्यभ्य च वो नमो नमः आसीनेभ्य शयानेभ्य च वो नमो नमः स्वपद्यो जागृत च वो नमो नमः स्तिष्ठद्यो दावद्भ्य च वो नमो नमः सभाभ्य सभाप्रतिभ्य च वो नमो नमः अश्वेभ्यो स्वपतिभ्य च वो नमः नमः आव्याधिनीभ्यो विभज्यन्तीभ्य च वो नमो नमः वगणाभ्यसृगुम् अतिभ्य च वो नमो नमः गृह्येभ्यो गृहपतिभ्य च वो नमो नमः व्रातेभ्यो व्रातपतिभ्य च वो नमो नमः गणेभ्यो गणपतिभ्य च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्य च वो नमो नमः महद्यभ्य क्षुल्लकेभ्य च वो नमो नमः रथिभ्यो रथेभ्य च वो नमो नमः रथेभ्यो रथपतिभ्य च वो नमो नमः सेनाभ्य सेनानिभ्य च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्य च वो नमो नमः स्तक्षभ्यो रथकार्येभ्य च वो नमो नमः कुलालेभ्य करमारेभ्य च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्य च वो नमो नमः इषुकृद्भ्यो न धन्वकृद्भ्य च वो नमो नमः मृगयुभ्यस्य निभ्य च वो नमो नमः स्वभ्यस्वपतिभ्य च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपतिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिसाय च विविष्टाय च नमो मेढुष्टमाय शेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीये च नमो वृद्धाय च समरुद्वने च नमो अग्र्याय च प्रथमाय च नमो आसवे च अजिराय च नमः शीघ्रियाय च सीव्याय च नमो ऊर्म्याय च वसन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च नमो मध्यमाय च बगल्बाय च नमो जगन्याय च बुद्धिमाय च नमो सोप्याय च बृहस्पत्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमो श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमो श्रवाय च प्रतिश्रवाय च नम आशुषेणाय च सूरधाय च नम सूराय च उभिन्दते च नमो वर्मिणे च वरूदिने च नमो बिल्विने च कवचने च नम श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च नम प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे शेषुदुमते च नमस्ते क्लेशवे चायुधने च नम स्वायुधाय च सुतन्वने च नम श्रुत्याय च पत्याय च नम काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो कूप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युच्चाय च नमो ईत्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च ओम हर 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 ओम नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमस्ते स्तीर्त्याय च नमः कूल्याय च नमः पार्याय च वार्याय च नमः प्रतराय चोत्रनाय च नमः आधार्याय च लाद्याय च नमः शष्पाय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवृद्ध्याय च नमः किकिंसिलाय च क्षयणाय च नमः कपद्ने च पुलस्तमे च नमो गोष्ठाय च गुह्याय च नमः स्थल्पाय च गेह्याय च नमः काट्याय च गर्वेष्टाय च नमो हृदयाय च निवेश्वाय च नमः पागुं सव्याय च रजस्वाय च नमः शुष्काय च हरित्याय च नमो लोप्याय च ओलोप्याय च नमो ऊर्म्याय च सूर्म्याय च नमः सुपर्ण्याय च पर्णसिद्ध्याय च नमो पग्रमाणाय च विष्णुते च विष्णुचेत चेद नमः अखिदते च प्रकिदते च नमो वक्खिरिकेभ्यो देवानागमृतेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिहतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित येषां पुरुषाणामेषां वसूनां मा भेर्मा रोमो येषां किञ्चनाममतो यादे रुद्रशिवा तनूर्शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया न मृजेवसे इमागं रुद्राय तव सेकपद्दिनेक्षे द्वीराय प्रब्रामहे मतिम् यथा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं
मृडानो रुद्रोतनो महेश्वति क्षयद्वीराय नमसा विधेमते यच्छञ्च मोचमनुरायते पिता तदस्याम तव पुत्र प्रणीतो मानो महन्तमुत मानो अर्भकं मानो वृक्षन्तमुत मानो वृक्षितं मानो वदे पितरं मोत मातरं प्रिया मानस्तरुवोरुद्ररिरीशः मानस्तोकेतनये मान आयुष्मानो घोषमानो अश्वेषु रिरीशः वीरान् मानो रुद्रभामितो वदिर्हविष्मन्तो नमसा विधेमते आराते गोगुणवत पूरुषग्ने क्षयद्वीराय सुमनमस्मते अस्तु रक्षा च नो अधि च देव बृह्यदा च न शर्मय च द्विबर्हाः स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीममुपहन्तु मृगं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वणुतु परित्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्वस्तनुष्वमेड्वस्तोकाय तनयाय मृडया मेडुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वचान आचर्पिनाकं बिभ्रता कहि विकृत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रसदा बाहोस्त्वहेतयः तासामीशानो भगव पराचीनामुखाकृति सहस्राणि सहस्रसो ये रुद्रादिभूम्यां तेषागं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भव अधि नीलग्रीवासिति कण्ठा सर्वा अदक्षमाचराः नीलग्रीवासिति कण्ठा दिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिका सहसा कपर्दिनः ये अन्येषु विवद्यन्ति पात्रेषु विवितो जनानु ये पदां पतिरक्ष ऐलबृधाय व्युदः ये तेतानि प्रचरन्ति सुखावन्तो निषङ्गिणः या एतावन्त च भूयागं स च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिश्वस्तेभ्यो दश प्राच्ये दश दक्षिणा दश प्रतिचेर्दचोदिचेर्दचोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं द्विष्मो यच्छनो द्वेष्टितं ओजिम्बे दधामि त्र्यम्बकमिजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सयावोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः स्वेषु सुधन्वायो विश्वस्य क्षयति भेषजस्या यक्ष्वाहा महेशौः मनसाय रुद्रं नमो विद्योमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सहस्रमयितुं पासा मृत्योमर्त्यहन्तवे तान् यज्ञस्य मायया सर्वान् वैजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओं नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसृतो रुद्रो मा विशान्तकः तेनानेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवों ओं शान्तिः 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 चमकम् अग्ना विष्णु सजोषसे मा वर्धन्तु वां गिरः दुम्नैर्वाजे विरागतं वाजच्च मे प्रसवच्च मे प्रयतिच्च मे प्रसिद्धिच्च मे दीतिच्च मे कृतुच्च मे स्वरच्च मे श्लोकच्च मे श्रावच्च मे श्रुतिच्च मे ज्योतिच्च मे सुवच्च मे प्राणच्च मे पानच्च मे व्यानच्च मे सुच्च मे चित्तञ्च मे आदित्यञ्च मे वाक्च मे मनच्च मे चक्षुक्ष मे श्रोत्रञ्च मे दक्षच्च मे बलञ्च मे ओजच्च मे सहच्च मे आयुच्च मे जराच मे आत्मा च मे तनोच्च मे चर्म च मे वर्म च मे अंगानि च मे स्थानि च मे परोगं शिश मे शरीराणि च मे ज्येष्ठं च मे आधिपत्यं च मे